शरीरं सुरूपं तथा वा कळत्रं यशश्चारुचित्रं धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं तत किम् धि सर्वं गृहं बान्धवा सर्वमे तद्जातम् मनस्केन लग्न गुरुरंघरि पद्मे तत किं तत किं तत किं तत किं षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं तत् किं तत् किं तत् किम् किम, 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 किम। विदेशेषु देशेषु धन्य सदाचारवृत्तेषु मत्तो न मनश्चेन लग्नं गुरो रङ्घ्रिपद्मी तत किं तत किं तत किं तत किम् क्षमामण्डले भूपभूपालवृन्दे सदा सेवितं यस्य पादारविन्दम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तत किं तत किं तत् किं तत यशो मे गतं दिक्षुदान प्रतापा जगद्वस्तु सर्वं करेय न भोगे न योगे न वा वाजिराजौ न कान्तामुखे नैव वित्तेषु चित्तम् मनश्चे न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः ततः अरण्ये न वा स्वस्य गेहे न कार्ये न देहे कि गुरोरष्टकं यः पठेत् पुण्यदेह यतिर्भो पतिर्ब्रह्मचारी च गेहे लभे वाञ्छितार्धं Mano... Mã...